नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। कोच्चि नगरे पर्यटनार्थमागता विदेशवनिता मंगलवारे प्रभाते 11:15 कोच्चि नेडुम्बाश्शेरी विमानपत्तनस्य स्फाटिकभित्तिं मारयित्वा भीतिं कृता अस्ति। भारतराष्ट्र पर्यटनार्थमागतां UK स्वदेशिनीम् इमां CISF संघः गृहीत्वा नेडुम्बाश्शेरी रक्षिस्थाने प्रावेशयत्। स्वस्य विसा कालावधिः अवसिता झटित्येव UK राष्ट्रं प्रत्यागच्छेत् इति उक्त्वा सुरक्षा भटैः साकं सा कोलाहलं कृतवती। रक्षिपुरुषः एदं त्रिशूर् मानसिकारोग्यकेन्द्रम् अनयत् च। भारत रेल संघः यात्रिकाणां सुविधार्थं स्वरैल् इति नूतन यात्रा आरक्षण आप् प्रावर्तयत्। आंड्रॉइड iOS उपभोक्तॄणां कृते ऐप् अत्यन्तं साहाय्यं भवति। टिकेट् बुकिंग, लाइव ट्रैकिंग, PNR स्टेटस् परिशोधना, भक्ष्यवस्तूनाम् अनुदेशः प्रभृति बहु सेवनानि अस्मात् नूतन ऐप् द्वारा कर्तुं शक्यते। रेल्वे विवरण केंद्र संघः एव अस्य नूतन आशयस्य पश्चात्तले अस्ति। धन्यवादः।